श्री रामकृष्ण मंगल शासनम मंगलम देशिकेन्द्राय यमिनां चक्रवर्तिने पराशक्तिस्वरूपिण्ये देव्यै मात्रे च मंगलम सत्यसंधस्य भक्तस्य क्षुदिरामस्य सूनवे गदाधराय मेदिन्यामवतीर्णाय मंगलम् गदाधरसुनाम्ने च भक्त्या वेष्टितचेतसे अनादृतान्यविद्याय मंगलम् ब्रह्मचारिणे भवतारण दक्षायाः सन्निधौ दक्षिणेश्वरे अपूर्वकालिका पूजा निरतायास्तु मंगलम् मथुरानाथ विश्वास सेवा निर्वृत चेतसे तपश्चरणशीलाय योगीशायास्तु मंगलम् साधकव्याज संदिष्ट सर्वाम्नाय सुवर्त्मने सर्वतंत्रस्वतंत्राय नित्यसिद्धाय मंगलम् तपसे ब्रह्मचर्ये च या स्वस्य सहधर्मिणी तस्या श्री शारदा देव्या भर्त्रे भवतु मंगलम् तोतापुरीयति प्राप्त चरमाश्रम हेतुके समाधौ निर्विकल्पाख्ये सुदीर्घस्थाय मंगलम् स्थिताय मातुरादेशात् जगदुद्धारकारणात् पूर्णाहंता स्थितौ भाव मुखे भवतु मंगलम् पश्यते मातरं स्त्रीषु मृत्पिण्डं कांचनं तथा सर्वभूतेषु च ब्रह्मा मायातीताय मंगलम् सदारोपि विरक्तानां यतीनां पुरतस्तु यः सदा शिवस्वरूपाय तस्मै भवतु मंगलम् ब्रह्मानन्दादि सच्छिष्य गणपूज्य पदायते तेषु दीप्तात्मबोधाय परमहंसाय मंगलम् गर्जद्वेदान्तसिंहेन विवेकानन्दरूपिणाम् अपास्तनिद्राभूर्येण कारितास्मै च मंगलम् संसारसागरोत्तार सेतुभूताङ्घ्रिरेणवे पुरवे सर्वलोकानां रामकृष्णाय मंगलम् ॐ स्था
व्यापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय मंगलम् मंगलम् गुरुदेवाय देव्यै मात्रे च मंगलम् मंगलम् भक्तवृन्देभ्य सर्वलोकाय मंगलम् मंगलम् भक्तवृन्देभ्य सर्वलोकाय मंगलम्।